नमः शिवाय। ॐ जस्याङ्के च विभाति भूधरसुता देवापगामस्तके भाले बालविदुर्गले च गरलं जस्योरसि व्यालरा सोऽयं भूतिविभूषणः सुरवरः सर्वाधिपः सर्वदा सर्वः सर्वगतः शिवः शशिनिभः श्रीशङ्करः पातु माम्। आइ हम शिवपुराण के एकटा 21 अध्याय के भगवान विष्णु स्तुति 5टा देवता सब सेहो मिलके केने छथि, तकर परिणाम ओ ई होइ छै जे महादेव स्वयं आबिकऽ ओ सुनै छथि आ ओ सुनिके नजदीकमे आबि जाइ छथिन। जहन ई पुराण होमय लागै छै तऽ ओ सभक कल्याण ओहिसँ होइ छै आ सभक से मंगलके से बात होमय लागै छै। तहि शिव पुराणक सम्बन्धमे हम आइ अपने लोकनिके ई सुनायब। शिव पुराण ओना एकटा प्रमुख तथा सुप्रसिद्ध पुराण छी। एहिमे परात्पर परब्रह्म परमेश्वरक कल्याणकारी स्वरूपक सुविस्तृत वर्णन अछि। शिव पौराणिक देवता मात्रे नहि छथि, अपितु पंचदेव सभमे प्रधान अनादि सिद्ध परमेश्वर छथि। शास्त्रादिमे महिमा मंडित महादेव छथि। वेद सभ एहि परम तत्वके अव्यक्त अजन्मा सभक कारण विश्व प्रपंचक स्रष्टा, पालक एवं संहारक कहि कऽ हुनक गुणक गान केने अछि। श्रुति सभमे सदाशिवके स्वयंभू, शांत, प्रपंचातीत, परात्पर, परम तत्व, ईश्वर सभक सेहो परम महेश्वर कहि कऽ स्तुति केने अछि। शिवक अर्थे छी कल्याण स्वरूप आ कल्याण प्रदाता। परब्रह्मक एहि कल्याण रूपक उपासना उच्च कोटिक सिद्ध आत्मकल्याणकारी साधक आ सर्वसाधारण आस्तिक जन सभक वास्ते कल्याणमय सर्वश्रेयस्कर अछि। प्रखर विद्वान रावण तऽ 10 बेर अपन मस्तकके काटिके हुनका दान केने छथि। शास्त्रादिमे तऽ देव, धनुर, ऋषि, महर्षि, योगीन्द्र, मुनीन्द्र, सिद्ध, गंधर्व, गंधर्वे नहि अपितु ब्रह्मा, विष्णु, शिवक उपासनामे दत्तचित्त रहैत छथि। तेँ अभीष्ट सिद्धिक लेल हम छी महेश्वर झा, हमरा द्वारा से हुनक स्तुति सब देवता स्तोत्र पाठ जे केने छथिन से पुराणमे, ओ पुराणमे हमहूँ कऽ रहल छी ओ स्तुति। आ ओ स्तुतिसँ सभक कल्याण होइ छै, सभक मंगल होइ छै। ओ सुनलाक बाद लोकके सर्व दृष्टिकोणसँ सर्वजन हिताय सर्वजन सुखाय हम ई स्तोत्र पाठ करै छी। आब सुनल जाय। उपमन्युवाच स्तोत्रं वक्ष्यामि ते कृष्ण पञ्चावरण मार्गतः योगेश्वरमिदं पुण्यं कर्जेन समाप्यते। जय जय जगदेकनाथ शंभो प्रकृति मनोहर नित्यचित स्वभावः अविगत अतिर्गत कलुख प्रपंच वाचामपि मनसां पद्मीमतीत तत्त्वम् सभा मनिर्लाभोगजय सुंदर चेष्टितः स्वात्मतुल्य महाशक्ते जय शुद्ध गुणार्णव अनंत कांति संपन्न दया सदृश विग्रह अतर्क्य महिमा धार जया नाकुल मंगल। एकरा सभक अर्थ छै कने बेसी लम्बा, एकरा पाछाँ हम एकर अर्थ हेतै तऽ से करब। निरंजन निराधार जय निष्कारणोदय निरंतरा निरंतर परानंद जय निवृत्ति कारण जयाति परमेश्वर जयाति करुणास्पद जय स्वतंत्र सर्वस्व जया सदिश वैभव जया वृत्त महाविश्व जयनावृत्त केनचित् जयोत्तर समस्तस्य जयात्यंत निरुत्तर जयाद्भुत जया क्षुद्र जयाक्षत जयाव्यय जया मे जया my Jaya भा भव जयामल। महाभुज महासार महागुण महाकथ महाबल महामाय महारस महारथ नमः परम देवाय नमः परम हेतवे नमः शिवाय शांताय नमः शिवतराय ते। त्वदधीन निजं कृष्णं जगद्धीश सुरासुरम् अतस्त्वद्विहितामाज्ञां क्षमते कोटिवर्तितुम्। अयं पुनर्जनो नित्य भवदेक समाश्रयः भवानतोऽनुगृह्यास्मे प्रार्थितं सम्प्रयच्छतु। जयाम्बिके जगन्मातर जय सर्वजगन्मयी जया नवधिकैश्वर्ये जयानुपम विग्रहे जय वाङ्मनसातीते जया चिद्ध्वान्तभञ्जिके जय जन्म जराहीने जय कालोत्तरोत्तरे जयानेक विधानस्थे जय विश्वेश्वर प्रिये जय विश्वसुधाराध्ये जय विश्वविजृम्भणी जय मंगल दिव्यांगी जय मंगल दीपिके जय मंगल चारित्रे जय मंगलदायिनी। नमः परम कल्याण गुण संचय मूर्तये त्वत्तः खलु समुत्पन्नं जगत्त्वद्येव लीयते त्वद्विनातः फलं दातु विश्वरूपिण शक्नुयात् जन्म प्रभृति देवेशि जनोऽयं तदुपाश्रितः अतोऽस्य तव भक्तस्य निर्वर्तय मनोरथम्। पंचभक्तो दशभुजः शुद्धस्फटिकसन्निभः ब्रह्मकला देहो देवः सकल निष्कलः शिवमूर्ति समारूढः शान्त्यतीतः सदाशिवः भक्त्या मयार्चितो मह्यं प्रार्थितं तं सम्प्रयच्छतु। सदा शिवाङ्कमारूढा शक्तिरिच्छा शिवा मया जननी सर्वलोकानां प्रयच्छतु मनोरथम्। शिवयोर्दैत्यौ पुत्रौ देवो हेरम्ब खलमुखौ शिवानुभावौ सर्वज्ञौ शिवज्ञानामृताशिनौ तीर्थौ परस्परं स्निग्धौ शिवाभ्यां नित्यसत्कृतौ सत्कृतौ च सदा देवौ ब्रह्माद्यैस्त्रिदशैरपि सर्वलोकपरित्राणं कर्तुमभ्युदितो सदा स्वेच्छावतारं कुर्वन्तौ स्वांशभेदैरनेकशः ताविमौ शिवयोः पार्श्वे नित्यनित्यं मयार्चितौ तयोराज्ञां पुरस्कृत्य प्रार्थितं मे प्रगच्छताम्। शुद्धस्फटिकसङ्काश मीशानाख्यं सदाशिवं मूर्धाभिमानिनी मूर्ति शिवस्य परमात्मा शिवार्थनिरतं शान्तं शान्ततीतं खामास्थितं पञ्चाक्षरान्तिमं बीजं कलाभिः पञ्चभिर्धृतं प्रथमावरणे पूर्वं शक्त्या स समर्चितं पवित्रं परमं ब्रह्म प्रार्थितं मे प्रदक्षतु। बालसूर्यप्रतीकाशं पुरुषाख्यं पुरातनं पूर्ववक्त्राभिमानं च शिवस्य परमेष्ठिनः शान्त्यात्मकं मरुत्संस्थं शम्भोपादार्थनिरतं प्रथमं श्रीबीजेषु कलासु च चतुष्कलं पूर्वभागे मया भक्त्या शक्त्या स समर्चितं पवित्रं परमं ब्रह्म प्रार्थितं मे प्रयच्छतु। अञ्जनादि प्रतीकाश मघोरं घोर विग्रहं देवस्य दक्षिणं वक्रं देवदेव पदार्थकं विद्यापदं समारूढं वह्निमण्डलमध्यमं द्वितीयं श्रीबीजेखु कला स्वष्टकलान्वितं शम्भो दक्षिण दिग्भागे शक्त्या समर्चितं पवित्रं परमं ब्रह्म प्रस्वं मे प्रदर्शतु कुङ्कुमक्षोदसङ्काशं वामाख्यं वरदेशभिक वक्त्रमुत्तरमीशस्य प्रतिष्ठायां प्रतिष्ठितं वारिमण्डलमध्यस्थं महादेवार्चने रतं तुरीयं श्रीबीजेखु त्रयोदशकलान्वितं देवस्योत्तरदिग्भागे शक्त्या समर्चितं पवित्रं परमं ब्रह्म प्रसुरं मे प्रदर्शतु। शङ्ख कुञ्जेन्दुधवलं सद्याख्यं सौम्यलक्षणं शिवस्य पश्चिमं वक्रं श्रीपादार्चने रतं निवृत्तिपदनिष्ठां च सिद्भ्यां समवस्थितं तृतीयं शिवबीजेखु कलाभिः शास्त्रिभिर्युतं देवस्य पश्चिमे भागे शक्त्या समर्चितं पवित्रं परमं ब्रह्म प्रार्थितं मे प्रयच्छतु वा। शिवस्य तु शिवायास्तः शिवभाविते तयोराज्ञां पुरस्कृत्य ते मे कामं प्रयच्छताम्। शिवस्य च शिवायाश्च शिखामूर्ति शिवासुजे सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छताम्। शिवस्य च शिवायाश्च वर्मणा शिवभाविते सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छताम्। शिवस्य च शिवायाश्च नेतृमूर्ति शिवास्तुते सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छताम्। अष्टमूर्ति च शिवयोर्नित्यमर्चन तत्परे सत्कृत्य शिवयोराज्ञां ते मे कामं प्रयच्छताम्। वामो ज्येष्ठस्तथा रुद्रः कालो विकर्णस्तथा बलो विकर्णश्चैव बलप्रमथनः परः सर्वभूतस्य दर्शनस्तादृशाश्चाष्टशक्तयः प्रार्थितं मे प्रयच्छन्तु शिवयोरेव शासनात्। अथानन्तश्च सूक्ष्मश्च शिवश्चाप्येकनेत्रकः एकरुद्रस्त्रिमूर्तिश्च श्रीकण्ठश्च शिखण्डिकः तथा तु शक्तयस्तेखां द्वितीया वदने अर्चिता ते मे कामं प्रयच्छन्तु शिवयोरेव शासनात्। महादेवादयश्चान्ये भवाद्याः मूर्त्यश्चास्तु तासामपि निःशक्तयः महादेवादयश्चान्ये तथैकादशमूर्तयः शक्तिभिः सहिताः सर्वे तृतीया वदने स्थिता सत्कृत्य शिवयोराज्ञां दिशन्तु फलमीप्सितम्। वृखराजो महातेजा महावेगसमं समास्वनः मेरुमन्दर कैलास हिमाद्रिशिखरोपमः सीताभ्रशिखराकार ककुदा परिशोभितः महाभोगेन्द्रकल्पेन बालेन च विराजितः रक्तास्य शृङ्गचरणो रक्तप्राय विलोचनः पीवरोन्नतसर्वाङ्गः सुचारुगमनोज्ज्वलः प्रशस्तलक्षणः श्रीमान् प्रज्वलन्मणिभूषणः शिवप्रियः शिवासक्तः शिवयोर्ध्वजवाहनः तथा तच्चरणन्यासपार्टापरविग्रहः गोराजपुरुषः श्रीमान् श्रीमच्छूलबलायुधः तयोराज्ञां पुरस्कृत्य स्वामे कामं प्रगच्छतु। नन्दीश्वरो महातेजा नगेन्द्र तनयात्मजः सोनारायण कैर्देवैर्नित्यमभ्यर्थवन्दितः सर्वस्यान्तः पुरद्वारि सार्धं परिगमैः स्थितः सर्वेश्वर सुमप्रख्यः सर्वासुरविमर्दनः सर्वेषां शिवधर्माणां मध्यक्षत्वे विखेचितः शिवप्रियः शिवासक्तः श्रीमच्छूलबलायुधः। शिवास्तु संसक्तस्तनूरक्तश्च तेरपि या सत्कृत शिवे राज्ञां स मे कामं प्रगच्छतु। महाकालो महाबाहुर्महादेवः इवापरः महादेवाश्रुतानां तु नित्यमेवाभिरक्षतु। शिवप्रियः शिवासक्तः शिवयोरर्चकः सदा सत्कृत शिवयो राज्ञां स्वमे सत्काङ्क्षितं। सर्वशास्त्रार्थतत्त्वज्ञः शास्ता विष्णोः परातनुः महामोहात्मतनयो मधुमांसा सर्वप्रियः तेव राज्ञां पुरस्कृत्य स्वमे कामं प्रगच्छतु। ब्रह्माणी चैव माहेशी कुमारी वैष्णवी तथा बाराही चैव माहेन्द्री चामुण्डा चण्डविक्रमा। एता वै मातरः सर्व सप्त सर्वलोकस्य मातरः प्रार्थितं मे प्रगच्छन्तु परमेश्वर शासनात्। मत्तमातङ्गवदनो गङ्गो मा शङ्करात्मजः आकाशदेहो दिग्बाहु सोमसूर्याग्निलोचनः ऐरावतादिभिर्दिव्यैर्दिग्गजैर्नित्यमर्चितः शिवज्ञानमदोद्भिन्न त्रिदशानामविघ्नकृत विघ्नकृत्या चासुरादीनां विघ्नेश शिवभाविं भावितः सत्कृत शिवयो राज्ञां स्वामी सतुकाङ्क्षितम्। खमुख शिवसम्भूतः शक्तिभद्रधरः प्रभुः अग्नेश्वरतनयो देवो ह्यपर्णातनयः पुनः गङ्गायाश्च गराम्बायाः कृत्तिकानां तथैव च विशाखेन च शाखेन नैगमेन चावृतः इन्द्रजित्येन्द्रसेनानी तारकासुरजी तथा शैलानां मेरुमुख्यानां वेधकश्च स्वतेजसा तप्तचामीकरप्रख्यः शतपत्रदलेक्षणः कुमारः सुकुमाराणां रूपोदाहरणं महत्। शिवप्रियः शिवासक्तः शिवापादार्चकः सदा सत्कृत शिवयो राज्ञां स मे सतुकाङ्क्षितम्। ज्येष्ठा वरिष्ठा वरदा शिवयोर्यज्ञे रता ततो तयो राज्ञां पुरस्कृत्य सा मे सतुकाङ्क्षितं। ते लोकवन्दिता साक्षात् दुर्गाकारा गणाम्बिका जगत्सृष्टि विवृद्ध्यर्थं ब्रह्मणाभ्यर्थिता शिवा। शिवाया पुरिभक्ताया भ्रुवोरन्तर्निस्थिता दाक्षायणी सती सिन्नेना तथा हेमवती हिमा कौशिक्याश्चैव जननी भद्रकाल्यास्तथैव च अर्पणायाश्च जननी पाटलायास्तथैव च शिवार्चनरता नित्यं रुद्राणी रुद्रवल्लभा सत्कृत शिवयो राज्ञां सा मे सतुकाङ्क्षितम्। चन्द्रः सर्वगणेशानः शम्भोर्वदन सम्भवः सत्कृत शिवयो राज्ञां स्वामे सतुकाङ्क्षितम्। पिङ्गलो गणपः श्रीमान् शिवासक्तः शिवप्रियः आज्ञया शिवयोरेव स्वमे कामं प्रगच्छतु। भृङ्गीशो नाम गणपः शिवाराधनतत्परः प्रयच्छतु स्वमे कामं प्रत्युराज्ञा पुरस्सरम्। वीरभद्रो महातेजा हिमकुन्देन्दुसन्निभः भद्रकाली प्रियो नित्यं मातॄणां चाभिरक्षिता। यज्ञस्य च शिरोहर्ता दक्षस्य च दुरात्मनः उपेन्द्रेन्द्रयमादीनां देवानां मङ्गतक्षकः शिवस्यानुचरः श्रीमान् शिवशासनपालकः शिवयो शासनादेव स्वमे सतुकाङ्क्षितम्। सरस्वती महेशस्य वाक्सरोजसमुद्भवा शिवयो पूजने शक्ता सा मे सतुकाङ्क्षितम्। विष्णोर्वक्षस्थिता लक्ष्मी शिवयो पूजने रता शिवयो शासनादेव सा मे सतुकाङ्क्षितम्। महामूर्ति महादेव्या पादपूजापरायणा तस्या एव नियोगेन सा मे सतुकाङ्क्षितं। कौशिकी सिंहमारूढा पार्वत्या परमासुता। विष्णुर्निद्रा महामाया महामहिषमर्दिनी निशुंभ शुंभ संहर्ति मधुमांसा सत्कृत शासनं मातु सा मे दिशतु। रुद्रा रुद्र समप्रख्या प्रमथा प्रथितौजसः भूताख्यास्त महावीरा महादेव समप्रभा नित्यमुक्ता निरुपमा निर्बन्धा निरुपप्लवा सशक्ते सानुचरा सर्वलोक नमस्कृता सर्वेषामेव लोकानां संहरणक्षमा परस्परानुरक्ताश्च परस्परमनुव्रताः परस्परमतिस्निग्धा परस्पर नमस्कृता शिवप्रियतमा नित्यं शिवलक्षणलक्षिता सौम्या गोला तथा मिश्रा शान्तरा विरूपाश्च स्वरूपाश्च नानारूपधरास्तथा सत्कृतशिवेव राज्ञां ते मे कामं दिशन्तु मे भय्या। देव्याः प्रियसखीवर्गो देवी लक्षणलक्षितः सहितो रुद्रकन्याभिः सखिभिः तृतीयाभरणे शम्भो भक्त्या नित्यं समर्चितः सत्कृत शिवेव राज्ञां स्वामे जसतु मङ्गलम्। दिवाकरो महेशस्य मूर्तिर्दीप्तसुमण्डलः निर्गुणो गुणसङ्कीर्णस्तथैव गुणकेवलः अविकारात्मकश्चाद्यः एकः सामान्यविक्रियः असाधारणकर्मा च सृष्टिस्थितिलयक्रमात् एवं त्रिधा चतुर्धा च विभक्तः पञ्चधा पुनः चतुर्था वर्णे शम्भो पूजितश्चानुगैः सह शिवप्रियः शिवासक्तः शिवपादार्चने रतः सत्कृत शिवेव राज्ञां स मे जसतु मङ्गलम्। दिवाकरखरङ्गानि गीताश्चादित्याद्याश्चाष्टशक्तयः आदित्यो भास्करो भानु रविश्चेत्यनुपूर्वशः अर्को ब्रह्मा तथा रुद्रो विष्णुश्चादित्रिमूर्तयः विस्तरा सुतरा बोधिन्याप्यान्याप्यायन्यपरा पुनः उखा प्रभा तथा प्रज्ञा संध्या चेत्तविशक्तयः सोमादिकेतुपर्यन्ता ग्रहाश्च शिवभापिता श्रेयो राज्ञा नृत्रा नृण्णा मङ्गलं प्रदिशन्तु मे। अथवा द्वादशादित्या तथा द्वादशशक्तयः त्रिखयो देवगन्धर्वा पन्नगाप्सरसाङ्गणा ग्रामण्यश्च तथा यक्षा राक्षसाश्च सुरास्तथा सप्त चत्वारास्ते सप्तछन्दो मया हया बालखिल्यादयश्चैव सर्वे शिवपदार्चकाः सत्कृत्य शिवयो राज्ञां मङ्गलं प्रदिशन्तु मे। ब्रह्मा च देवदेवस्य मूर्तिमण्डलाधिपः चतुःषष्टिगुणैश्वर्यो बुद्धिः तत्त्वे प्रतिष्ठितः निर्गुणो गुणसङ्कीर्णस्तथैव गुणकेवलः अविकारात्मको देवस्तथा साधारणः पुनः। चत्वारश्च तथा वेदास्येतिहासपुराणकाः धर्मशास्त्राणि विद्याभिर्वैदिकीभिः समन्विताः परस्पराविरुद्धार्थाः शिवप्रकृतिपादकाः सत्कृत शिवेव राज्ञां मङ्गलं प्रदिशन्तु मे। अथ रुद्रो महादेवः शम्भोर्मूर्तिर्गरीयसी बाह्वेयमण्डलाधीशः पौरुषैश्वर्यवान् प्रभुः शिवाभिमानसम्पन्नो निर्गुणस्तु गुणात्मकः केवलं चात्मकश्चात् राजसस्यैव तामसः अविकाररतः पूर्वं ततस्तु समविक्रियः असाधारणकर्मा च सृष्ट्यादिकरणात् पृथक् ब्राह्मणोऽपि सुरक्षिता जर्कस्तस्य तत्सुतः जर्कस्तनयश्चापि विष्णोरपि नियामकः बोधकश्च तयोर्नित्यमनुग्रहकरः प्रभुः। आखण्डाण्डस्यान्तर्बहिर्वर्ती रुद्रो लोकदयाधिपः शिवप्रिय शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य स मे दिशतु मङ्गलम्। तस्य ब्रह्मखलङ्गानि विद्येशानां तथाष्टकं चत्वारो मूर्तिभेदाश्च शिवपूर्वा शिवार्चका शिवो भवो हरश्चैव मृगश्चैव तथा परः शिवस्याज्ञां पुरस्कृत्य मङ्गलं प्रदिशन्तु मे। अथ विष्णुर्महेशस्य शिवस्यैव परा तनुः बारितत्वादिपः साक्षादव्यक्तपदसंस्थितः निर्गुणः सत्त्वबहुलस्तथैव गुणकेवलः अविकाराभिमानी च त्रिसाधारणविक्रियः असाधारणकर्ता च सृष्ट्यादिकरणात् पृथक् दक्षिणाङ्ग भवेनापि स्पर्धमानः स्वयंभुवा आद्येन ब्रह्मणा साक्षात् सृष्टस्रष्टा च तस्य तु अण्डस्यान्तर्बहिर्वर्ती विष्णुलोकदयाधिपः असुरान्तकरश्चक्री चक्रस्यापि तथानुजः प्रादुर्भूतस्य दशधा भृगुशापछलादिह भूभारनिग्रहार्थाय स्वेच्छया वातलक्षितौ अप्रमेयबलो मायी मायया मोहयन् जगत्। मूर्तिं कृत्वा महाविष्णुं सदा विष्णुमथापि वा वैष्णवैः पूजितो नित्यं मूर्तिस्त्रयमयासने शिवप्रियः शिवासक्तः शिवपादार्चने रतः शिवस्याज्ञां पुरस्कृत्य स्वमे दिशतु मङ्गलम्। वासुदेवो निरुद्धश्च प्रद्युम्नश्च ततः परः सङ्कर्षणः समाख्याता ततस्रो मूर्तयो हरेः मत्स्यः कूर्मो वराहश्च नारसिंहोऽथ वामनः रामत्रयं तथा कृष्णो विष्णुस्तुरगवक्त्रकः चक्रं नारायणशास्त्रं पाञ्चजन्यं च शार्दकं सत्कृत्य शिवेव राज्ञां मङ्गलं प्रदिशन्तु मे। प्रभा सरस्वती गौरी लक्ष्मीश्च शिवभाविता शिवयो शाश्वता देव मङ्गलं प्रदिशन्तु मे। इन्द्रोऽग्निश्च यमश्चैव निरतिर्वरुणस्तथा वायुः सोमः कुबेरश्च तथेशानस्त्रिशूलधृक् सर्वे शिवार्चनरता शिवसद्भावभाविता सत्कृत्य शिवयो राज्ञां मङ्गलं प्रदिशन्तु मे। त्रिशूलमथ वज्रं च तथा परशु सारकौ खड्गपाशाङ्कुशाश्चैव पिनाकश्चायुधोत्तमः दिव्यायुधानि देवस्य दिव्याश्चैतानि नित्यशः सत्कृत्य शिवयो राज्ञां रक्षां कुर्वन्तु मे सदा। रूप कहलहुँ जे दोसर जे छै आब अथी बाजबै ने, आब कनिए कालके यौ की।